ओम गणानां त्वा गणपतिं वामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदां शृण्वन्नोतिभिस्सीदसादनम् श्रीगुरुं विजामहे सुगन्धिं पुष्टिवर्धनम् गुरुवारुकविबन्धनान् मृत्योर्मुक्षीयमामृतात् वन्दे गुरूणां चरणारविन्दे सन्दर्शितस्मार्तसुखावबोधे जनस्येकाङ्गलिकायमाने संसारहलमोहशान्ते गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गवामध्ये वसाम्यहम्। श्रीमज्जगद्गुरु शंकराचार्य श्री श्री राघवेश्वर भारती स्वामी महाराज की इदं फलं मया देवा स्थापितं पुरतस्तव तेन मे सफलाव्याप्तिर्भवेत् जन्मनि जन्मनि पूर्णफलं समर्पयामि। ब्रह्मचासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अवतारं अवधातारं अवानोचानं शिष्यं अवपश्चात्तात् अवपरस्तात् अवोत्तरात् अवदक्षिणात् अवदूर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् वाङ्मयः स्वं चिन्मयः त्वमानन्दमयः स्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि दृश्यते सर्वं जगदिदं त्वयि प्रतीयते त्वं भूर्भुवः नलो निलोकः चं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि त्वं शक्तित्रयात्मकः त्वामेव ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं गणादि अनन्तरम् अनुस्वारः परतरः अर्धे दुरसितं तारेण वृत्तम् एतत्त्वम् अनुस्वरूपम् ज्ञानभूतरूपम् उदारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुणिता सन्धिः विद्या गणकंशिः विजगत् गायत्री छन्दः श्रीमहागणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं भाषमन्तशधारिणं हृदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टादो प्रकृते पुरुषात्मनम् एवं ध्यायति यो नित्यं स योगी योगिनामरः। ओम नमो राधपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवस्याय वरदमूर्तये नमः। एतत् सर्वशीर्षं योगीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्निपाते स सर्वत्र सुखमेते स पञ्चमहापापमुच्यते सायमधियानो जगतं पापं नाशयति रातरधियानो पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधियानो भवति धर्मार्थकामोक्षञ्च विन्दति इदमथर्वशीर्षमशिष्याय देयं यो हि मोहानाद्दर्शिते सपापीयान् भवति सहस्रावर्तनाद्यं नामपठेते कन्तमनेन साधयेत् अनेन गणपतिमभिषेचते स वाग्मी भवति चतुर्षामनस्मिन् जपते स विद्यावान् भवति इत्यथर्वणवाक्यं
ब्रह्माध्यावरणं व्यादमेते यो दूर्वाङ्कुरयति स वै श्रवणो भवति दोराजयति यशोवा भवति धन्यवान् भवति यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति यस्याजतमिच्छयते सर्वं लभते सकलं भवते अष्टो ब्राह्मणान् समीग्राह्य सूर्यवर्चस्वी भवति सूर्यग्रहे सिद्धमन्त्रो भवति महाविघ्नान् प्रमुच्यते महादोषान् प्रमुच्यते महापापान् प्रमुच्यते महामृत्युवायान् प्रमुच्यते सर्वविभवते भवति य एवं वेद इति सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम जातवेदसे सुनमाम सोमकराति वेदा गणपति दुर्गाणि विश्वानामे सत्योमितात्मे तामतीवर्णां तपसा ज्वलन्ति मयिरोचनी कर्मामलेषु जुष्टा दुर्गां देवी शरणमहं प्रपद्ये सरसे नमः। अग्ने त्वं वारयामि अस्मान् स्वस्ति विरति दुर्गाणि स्वाहा भूष पृथ्वी बहुलान पूर्वे भातो गायत्र्याय शिवाः विश्वानि नो दुर्गः जातवेदः सिन्धुर्नामातुर्दातपश्ये अग्ने अत्रिवन्वनसारणानां बोधविदातनूनाः प्रतनादिकं देवो अतिदुरितात्तनिः रत्नोऽधिगमिज्यो अध्वरे सदाचोत्तानुयच्छससे स्वाञ्चाग्ने तन्मं कृप्रयस्मान् व्यञ्च सौभगमानस्व गोविज्जुष्टमय ज्योतिषितं तवेन्द्रमष्टमोरसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकैकमानयन्ता। ओम देवी माजमजनीं तदेवाः सां विश्वरूपा विश्ववर्धन्ते सानोन्द्रेशमूर्जन्त्वानां हेनुवाक्ष्मान् पशुस्कृतेषु यदुराग्वदन्ते विचेतनानि राष्ट्रीय देवानां विशदानन्द्र यदस्रभूषेपयान्ते पश्यदस्यां प्रमध्यरामम् अनन्तामन्तादभिनन्दनां महीमं यस्यां देवाद दुर्बोधनानि एकाक्षरं द्विपदाभुषट्पदां च वाचं देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वा पशवो मनुष्याः वाची मा विश्वा भुवनानिर्पिता सानो भवन्जुषतामिन्द्रपत्नी वागक्षरं प्रथमजातस्य वेदानां माता अमृतस्य नाभिः सानो जुषाणोपयज्ञमागातु अवन्ति देवी स्वामेकस्तु यां ऋषयो मन्त्रकृतो मनीषिणः अन्वैश्चन् देवास्तपसाश्रमेण तां देवीं वाचं हविषाय जामहे सानो ददातु सुकृतस्य लोके चत्वारि वा परिमिता पदानि तानि विदुर्ब्राह्मणाय मनीषिणः पुरातेनि निहितानि गयन्ति तुरीयं वाचो मनुष्या वदन्ति। ओम शांति शांति शांति। तस्य रुद्रस्य कृष्णस्य अनुष्टुप् छन्दस्य अघोरऋषिः अनुष्टुप्-छन्दः श्रीरुद्रस्य मूर्तिस्वरूपो सकलस्य रुद्राध्यायस्य तेजसो देवता एकागायत्री छन्दः तिस्रोऽनुष्टुपः तिस्रपङ्क्तयः सप्तानुष्टुपौ जगत्यौ अहमेति ऋषिः जगति छन्दः नमस्ते प्रभापत्यनाथेनः ओम मनोज्योतिर्जुषधामाज्यं विच्छिन्नं व्यज्ञानसमकन्ददातु या इष्टा उसमोत्तराचिन्ता कविशाक्तेन ब्रह्मात्मने विष्टिकाभ्यामार्यायिमा
ओम भगवद्गीता सविताजनानां योगवायुव प्रवयामुज्यानां प्रभावस्थितनयां विष्णुमात्मने तदिव्याः शिरसे स्वाहा ओम मूर्धानं देवा अर्तिं पृथिव्या वैश्वानप्रकाय जातमग्निं कविसम्राज्यमुदितजानाम् आसन्नापाञ्जलेन्द्र देवाः रुद्राग्ने ब्रह्मणाय ओम मर्माणि देवस्मविचारयामि सोमस्वाराजामृतेनाभिवस्ता उर्वरी यो परिवस्ते कस्तुजयन्तल्पामलदं देवाः ओम विचन्दरुतपर्यंशल्योबाणवाङ्गा अनेशनशेषवहापुष्पति सदाशिवाभ्यां महानेत्रतया ओम सहस्राणि सहस्रदा बाहुहस्तवैकया तासामीशानामकरोपणाशी नामकाकृते सर्वात्मे शांतं पद्मासनस्थं शशधरमुकुटं पंचवक्त्रं त्रिनेत्रं चूलं वज्रं च खड्गं परशुमभिर्मेकवादिं नागं वाचं च घण्टामतवरदकरं नाङ्कुशं वामभागे ज्ञानालङ्कारदीप्तं पटिलमणिमुण्डोऽपि सदाशिवाग्निमा ब्रह्माण्डं व्याप्तदेहा वसितसितरुचोपासयन्तो जङ्गये घण्टे कालातपर्दा कलितये शिखराच्छण्डगोधनास्ता रुद्राक्षपूषा प्रथमया शाम्भवान्मूर्तिवेदा रुद्रा श्री रुद्रशोक्ल प्रकटय भवान् प्रयच्छन्तु सौख्यं श्री हरिहरात्मकाय नमः कैलासशिखरे रम्ये शङ्करस्य शिवालये देवताशिवसङ्कल्पमस्तु गगनवर्णं पल्लवादिनसं नीलकण्ठविञ्चयाजमानन्दशेखरं त्रिनेत्रं मान्यं पारितोषादुतगणमुद्रेकं जगव्यादनानं श्रीरुद्रमावाहयामि भृगव्यादस्य सर्वश्चानिरुद्धिश्चामहे कवाद अहिर्बुद्धिस्विराटिश्च भवनाथो महेश्वरः तानुर्भवश्च कामाले रुद्राय कातुषस्मिता ओम इडारे ओम मने जनी बृहस्पति रुद्रामदाय संस्कृतिश्वे देवासु प्रवाच प्रतिमा धर्मामाय मुझे मधुमनिष्ये मधुजनिष्ये मधुवक्षामि मधुवदिष्यामि मधुवदिनि देवे वाच मुद्यासं शोषेण्या मनुष्ये यस्तम्मा देवा अवुज्य शोभाय पितरं ओम शांति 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 ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यो प्रोदशवे नमः नमस्ते अस्तुतकर्णे बाहुभ्यां नमः यादृशश्वतमा शिवं बभुवते नमः शिवाय लोकयानो क्रमणया यादे रुद्रशिवातमोरघोरामाप्रकाशिने तयानस्कर्वा सिन्धमया गिरिशन्तापशापशी या विषं गिरिशन्तास्ते वत्सस्तरे शिवाङ्गिरिकतां कुर्मायिं सेपुरुषङ्करता शिवेन वचसा त्वा गिरिशाच्छावगामसि यदान सर्वविचरते समस्मनासतो अद्योवदयोक्ता कथमनियोक्ष अहितुष्य सर्वा अंतर्मयं सर्वा अर्षिणानुगान्यः अरव्यस्ताम्रोपुरुषमङ्गला ये देमा रुद्रा विको दुष्यन्ता सर्वशो वैशा पुरेणैमहे असव्यो वसत्पतिनीलग्रीवो विरोधः उदयनं गोपालशन्नशन्नार्यः उदयनं विश्वाभूतानि सृष्टो मयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय विष्णवे अदोये अतत्त्वानोऽहं तेजोनमः प्रभुञ्जनमस्मोयोरात्तियोज्यां याश्च देहस्ते शोभराकामकोपा भवतत्यदनुष्टभुत्सात्राक्षते जिशीरे शल्यानामुखा शिवो नः सुमना भवान् ये जन्मनुप्रवर्तिनो शल्यो बाणवामुखा अनेशन्नसे स्वाहापुरस्सृजते यादे एतमे विस्तरास्ते उपमोदेनः कयास्मान् विश्वतस्मै मया परिपूजा नमस्ते अस्वायुधायानाथाय दुष्टवे उभाभ्यां तते नमो बाहुभ्यां तवदन्वने परिदेदन्वनो हेतिरस्मान् प्रणतुलेश्वरः अतो यस्मिष्टवाय तस्मै विदये नमः श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्ने कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये शाच्यपये नमो नमः उच्चैर्गानिकेशे नमो नमः हरिकेशायो पवीलिने पुष्टानां पतये नमो नमः भवस्य हेते जगतां पतये नमो नमः रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूराय अत्यायनानां पतये नमो नमः मोहितास्तपतये वृक्षाणां पतये नमो नमः वाणिजाय कस्यानां पतये नमो नमः कुन्तये वायुलस्वदाय
उच्चैनां पतये नमो नमः उच्चैर्घोषाय कृते मध्वेनां पतये नमो नमः कृतवीराय तावते सत्त्वनां पतये नमः अवसमानाय दिव्यादिनां पतये नमो नमः तुभाय शङ्किनाय सेनानां पतये नमो नमः निशङ्किराय शिवते तस्कराणां पतये नमो नमः वञ्चले परिवञ्चले स्थायूनां पतये नमो नमः निचरवे पिञ्चराय रण्यानां पतये नमो नमः श्रुताविभ्योधिकां सद्व्यामुष्कलां पतये नमो नमः श्रीमद्योगञ्चरभ्यप्रयुक्तानां पतये नमो नमः शेषिणे पिञ्चराय पुञ्जानां पतये नमो नमः इषमद्योधन्मामिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिलदानेभ्यश्च वो नमो नमः आयुष्यज्ञोऽस्यभ्यश्च वो नमो नमः षड्भ्योऽभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सुभद्भ्योजागभ्यश्च वो नमो नमः तिष्ठभ्योगावभ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमः पश्येभ्यश्च वो नमः महाव्याधिरेभ्यो विद्येभ्यश्च वो नमो नमः गणाभ्यश्च वो नमो नमः गणसमदेभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विलोपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यश्च वो नमो नमः विलोपेभ्यश्च वो नमो नमः तेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानीभ्यश्च वो नमो नमः क्षत्रभ्यश्च संग्रहीतभ्यश्च वो नमो लक्ष्यभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्माणेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः निषकृभ्यो तन्नकृत्भ्यश्च वो नमो नमः मृगयुभ्यश्च शनिभ्यश्च वो नमो नमः सर्वेभ्यश्च वो नमः नमो वाय नमः नमः शर्माय नमः शुभे च नमः नीलग्रीवाय श्रीकण्ठाय च नमः कपर्दिने च वृत्तकेशाय च नमः सहस्राक्षाय च शतकन्मने च नमः गिरिशाय च श्रीविष्टाय च नमः मेघक्षमाय च सुमते च नमः दुष्टाय च वामनाय च नमः व्राते च वशीयते च नमः वृद्धाय च सौरध्वने च नमः प्रियाय च प्रथमाय च नमः आशवेजाधिराय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय च वसुन्याय च नमः श्लोकस्याय च दीप्याय नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च पुण्याय च नमः सौभ्याय च प्रसर्याय च नमो याम्याय च सेव्याय च नमो गौर्याय च कन्याय च नमो ज्योत्याय च वसान्याय च नमो वन्याय च तक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसेनाय च सुपताय च नमः शूराय च विगते च नमो वर्मिणे च वरुणे च नमो बिल्वे च वरुणे च नमः सुदाय च देनाय च नमो दुर्गाय च नित्याय च नमो विष्णवे च प्रमुषाय च नमो दुर्गाय च प्रहिताय च नमो निषङ्गिणे च सुमते च नमः दीप्ते च वेदादिने च नमः स्वायुताय च गन्वने च नमः सुत्याय च पत्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च परस्याय च नमो नाट्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वश्याय च नमो बीजाय च विद्युत्याय च नमः ईन्द्रियाय च कप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तुर्याय च नमः स्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः गंगाय च विष्णुपते च नमः उग्राय च भीमाय च नमः उग्रेव्याय च दूरेव्याय च नमः उग्रे च अनीयसे च नमः वृषेभ्यो वरेभ्यो नमस्काराय नमः शम्भवे च मयूरे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः देव्याय च कुल्याय च नमः कार्याय च वार्याय च नमः प्रसरणाय चोत्तरणाय च नमः दार्याय च दाद्याय च नमः शक्त्याय च मेन्याय च नमः शिखत्याय च भाग्याय नमः हिरण्याय च प्रपद्याय च नमः किंशयाय च सेनाय च नमः कवर्दिने च पुरस्ते च नमः घोष्ट्याय च गच्छाय च नमः स्थल्प्याय च गेख्याय च नमः काट्याय च लघ्वरेष्ठाय च नमः हृदयाय च द्वेष्टाय च नमः पाकसव्याय च शस्याय च नमः शिष्याय च नित्याय च नमः लोप्याय च औरप्याय च नमः पूर्णाय च सोम्याय च नमः पर्णाय च पर्णशिष्याय च नमः प्रमाणाय च विघ्नते च नमः आकृते च प्रकृते च नमः भक्तिते देवानुकूले नमो क्षीरकेभ्यो नमः विष्णुकेभ्यो नमः विरुद्धेभ्यो नमः विरुद्धेभ्यः ब्राह्मेन्द्रसत्त्वेन येषां पुरुषाणां येषां पशूनां येषां पितॄणां याते रुद्रशिवा तनुष्वा शिवा रुद्रश्री श्रीदया दिवसे रुद्राय दिवसे कपदे वीराय प्रभाय समसद्युपदे चतुष्पदे विश्वं वशम्नामे अस्मिन् नाम मृडानो नौतुमेस्तदे वीराय
यश्चयोश्चमुदायजे पिता तदशां रुद्रप्रणीतो मानो महान्तं यमानो सर्वकमानं संक्रतमानं श्रीतमन् मानो वदे पितरं भूतमातरं प्रियामानस्तवोत्तरेजा मानस्तोकेतने मान आयुष्मानो गोष्मानो विश्वेशरीजा वीराजमानो रुद्रभामितो हरिस्वतो नमसाविने मते आनंदे गोत्नांतपूर्णशब्दे क्षयद्वीराज सुमनमस्मेते अस्तु रक्षा च हरिचदेव भूयराज नश्यमयन्त विपदा त्वेतु संगतसिंहान् विजयनमीमात्मकुर्वान् करायते समां मन्यते अस्मन्यवं सुचेना परिनिर्वाग्रस्य त्रिपुरात्मकेशस्य धर्मत्रकायो आदिरामाद्यस्तनश्चमेव तोगायत्र्यायण एतमशरमनिश्वासस्मराभवान् विकिरीत विलोहित नमस्ते स्तु भगवान् यास्ते सहस्रं हेतुं सहस्राणि सहस्रनामावृत्तयेते तासामीशा लोकगोपराचि नामाग्नि सहस्राणि सहस्रजोयन्तादिव्या तेजामुदास्यात्मन्मातर्मसे अस्मे मातर्वे एतनिसमावति नीलग्रीवासितिकण्ठा सर्वादास्यमातराः नीलग्रीवासितिकण्ठाधिपतिमुद्रावैश्राः ये वृक्षे सत्विजरा नीलग्रीवाभिहोषाः ये भूतानामधिपतिऔषितासक्तपतिना ये नले शिव्यसुपात्रेषु सौजनानां ये वकामदक्षयजगाविदाः ये एतानि प्रचलन्ति सदावन्तो विषयिणः य एतावन्तस्य भूयाभूतश्रीशास्त्रादश्रे तेषां गुणाश्रयामि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामं नमासो दशविशास्ते दश प्राचेर दश दक्षिणा दश प्रदीप्ये दशार्धे चेकशोद्वास्तेभ्यो नमस्ते नमोऽयं देशाय सर्वे पितो वेदामि ॐ नमः शिवाय ॐ नमो नारायणाय ते नमः मिदामहे सुनग्निं पश्यवर्धनं गुरुवादुर्गन्धनां गच्छोपक्षेमामृतान् ये ते सहस्रमयं पाशामृतौर्गायन्तवे तानि यज्ञस्य माया सर्वाणि मेधामहे नृत्यवे स्वाहा नृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मत्युर्मे पाहि ॐ नमो भगवते रुद्राय विष्णवे मत्युर्मे स्वाहा तदाशु ॐ नमो भगवते रुद्राय ॐ नमो शिवाय ये चेमा रुद्रावितो दिक्षिता सात्रो वैलाभ्रेणैमहे असव्यो वस्त्रपलीलग्रिवोऽभिवृता सुदैनं भोपालसंसुधार्यः सुदैनं विशाभूतान्सौम्यादिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय भिषे अतो ये तत्सत्त्वान् वन्दे ब्रह्मः तममुल्यतमोयोरात्तिरुज्जान् याश्चर्यस्तशोपरातपगोपान् सहस्राक्षते सुते विशेषीयान्यमरस्मराभवा वीर्यन्तनुतपतिनौशल्योपाणमापुता अनेशनुशेषवावश्यते यादे हेतुनेषुतास्ते भगवतेन दयास्मान् विशतत्वमेकया प्रतिविदा पुनस्ते स्वामिभायान्नमुतारञ्चवे उभाव्यां गते नमोऽहं गणपतोगणे परिवेदनायतस्मात् अतो यस्मिस्तवाय नमो यज्ञभावे श्रीधान्ये निशान्तपतये नमो नमः वृक्षेभ्यो नीलेशेभ्यो प्रचोदापतये नमो नमः सद्विघ्नाय विषेमगे प्रीणापतये नमो नमो वृषाय व्याधिने ज्ञानापतये नमो नमो नीलेशायोपवीतने पुष्टानापतये नमो नमो गुरुस्येते जगतापतये नमो नमो गायत्कामिनीश्चेतानापतये नमो नमः सुदायान्यायमानापतये नमो नमो वैदायस्तपतये वृक्षाणापतये नमो नमो वाणिजाय कक्षाणापतये नमो नमो भुवन्तये वाणिजाय श्रुतीनापतये नमो नमः उच्चैघोषाय कृतेने भक्तीनापतये नमो नमः कविताय तत्त्वनापतये नमः श्यामालाय व्याधिनीनापतये नमो नमः कुकुमाय शङ्करेयस्तेनापतये नमो नमः निशङ्कराय श्रीमते तस्कराणापतये नमो नमः पञ्चते परियुज्यते स्थायुनापतये नमो नमः निशेनवे परिचायारण्यानापतये नमो नमः स्वामिभूतिकां सद्वंशदापतये
पदये नमो नमः श्रीमद्गोनचन्द्रप्रवृत्तानां पदये नमो नमः श्रीगिरिजराय पुरुषाणां पदये नमो नमः श्रीमद्गोधर्माभ्यश्च वो नमो नमः आसन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयश्चद्योषितेभ्यश्च वो नमो नमः सद्योविद्याभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सुबुद्ध्यो जागृतभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः स्वाभ्यश्च स्वापदिभ्यश्च वो नमो नमः अश्वेभ्यश्च वो नमः नमः व्याधिभ्यो विद्यन्तेभ्यश्च वो नमो नमः वो नमो नमः वृक्षेभ्यो वृषपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विलोपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः माभ्यश्च वो नमो नमः इभ्योरतेभ्यश्च वो नमो नमः तेभ्यो तपतिभ्यश्च वो नमो सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यश्च वो नमो नमः दक्षभ्यो रथधारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमो नमः पुण्यशेभ्यो निषादेभ्यश्च वो नमो नमः शस्त्रभ्यो धनुष्भ्यश्च वो नमो नमः मृगयुभ्यश्च वो नमो नमः सर्वेभ्यश्च वो नमः नमो भवाय चन्द्राय नमः सर्वाय चक्षुषे नमः मीनग्रीवाय श्रीकण्ठाय नमः कपर्दिने चतुर्थकेशाय नमः सहस्राक्षाय शततन्वने नमः गिरीशाय नमः वीरुष्टमाय चेष्मते नमः स्वाय नमः नमः राधे च वर्षीयते नमः वृद्धाय संवृद्धये नमः प्रियाय समाय नमः आशवेक्षाय नमः शीघ्राय च शीघ्राय नमः भूम्याय च स्वन्याय नमः श्लोकस्याय च दीप्याय च नमो अजेताय जनिष्ठाय नमः पूर्वजाय च प्रजाय च नमो मध्यमाय च पदविभाय नमः जन्याय बुद्धियाय नमः सौभ्याय प्रतिसर्याय नमः नाम्याय क्षेम्याय नमः वर्याय कल्याय नमः श्लोक्याय च साम्याय नमः मन्याय च कक्षाय नमः श्रवाय च प्रतिश्रवाय नमः आश्वेनाय च सुमिताय शूराय च गोविन्दते च नमः वरणे च रुचिने च नमः विर्मे च उचिने च नमः सुताय सेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दुष्टवे सप्रमुचाय च नमो दूताय च प्रेलाय च नमो निषङ्गिने च श्रीपते च नमः दीपे सवितायुधने च नमः स्वायुधाय च कर्मणे च नमः शुद्ध्याय च मध्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च हरिचन्द्राय च नमः गोप्याय च वृद्धाय च नमो वश्याय च नमो मेध्याय च विद्युताय च नमः ईन्द्रियाय च कव्याय च नमो आद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च सुमते च नमः उग्राय च भीमाय च नमः देवताय च सूर्यदेवताय च नमो इन्द्राय च हरियासे च नमो ऋषेभ्यो ऋकेशेभ्यो नमस्काराय नमः शम्भवे च महेश्वराय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः श्रीर्जाय च कूलाय च नमः पार्याय च भाग्याय च नमः प्रसरणाय च उत्तरणाय च नमः भाग्याय च नाट्याय च नमः शस्याय च तीर्याय च नमः चिरत्याय च नमः विन्याय च प्रपद्याय च नमः योगाय च सेनाय च नमः कपर्दिने च पुरस्ते च नमः भुष्टाय च कृष्णाय च नमः सर्व्याय च केशाय च नमः काट्याय च कपरेशाय च नमः आदित्याय च केशाय च नमः आदित्याय च कृष्णाय च नमः शुष्काय च विद्याय च नमः लोप्याय च लभ्याय च नमः भूम्याय च सूर्याय च नमः वर्णाय च प्रणशताय च नमः ग्रहमाणाय च प्रदे च नमः ग्रते च प्रकृते च नमः देवान् नमो नमः श्रीमतेभ्यो नमः श्रीमतेभ्यो नमः श्रीमतेभ्यो नमः चतुष्पदे विश्वं रामे अस्मिन् मृणालो रुद्रो महेश्वरी चेद्वीराय प्रसाविनीमहे यश्चञ्चयोश्च मधुरायते पिता तदश्यामतो रुद्रप्रीतो मानो महान्तबुधमानो अनुतमानो मानो मुनि पितरं भूतमातरं प्रियामानस्तोत्रीशा मानस्तोकेतनीये मान आयुष्मान घोषमान विश्वेशरीशा वीरान् मानो रुद्रवामितो विश्वन्तो नमसाविनीमहे आराध्ये भोग्नं पुरुषण्ये चेद्वीराय नमस्ते देवस्तो रक्षाति एवं दुर्गदा मत्सरणे चतुराम् दुहेषु गन्धर्वदेवान् मृगन्धभीमवद्विक्रम ब्रह्मचरित्रे कृष्णवान् अस्मन्योपदेया परिणोद्रसे कर्मानुपरिवेशकमद्रगायो अववदनामगोद्वैतनसुमेकस्तुलायतिनाविपुर मेरुष्टमशोतमशोरस्मनाभवा परमे रक्षायुद्धात्मतिमसान आचर्भिनाभ्युपप्रदामि विगिरितकरोहि तन्मस्तेन्दुवा
याते शास्त्रपुरुषनिबद्धता सहस्राणि सहस्रावस्तवेत रासामीशानुपराचि नामकास्ते सहस्राणि सहस्रादिभूम्याः एषा सहस्रयमचने उतरानुमुषै अस्मिन् मातर्णवे परिचय भवादि नीलग्रीवासिकण्ठाः समाजात्मानकाः नीलग्रीवासिकण्ठाः समुद्रावसिकाः ओम नमः शिवाय ओम नमो नारायणाय तेनमयामे सुगंधि पुष्टिवर्धनम गुरुवारुकवंदनान् मृत्यों चेयागानि एते सहस्रमण्डपाशामृत्यो प्रत्यायन्तमे तानेत्य समाया सर्वाणि विजामे पृथिवी स्वाहा ओम नमो भगवते रुद्राष्टमे मंत्रुमे पाहि ओम नमो भगवते रुद्राष्टमे मंत्रे स्वाहा सदा शिव ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रवत्योदये नमः नमस्ते अस्तु तन्मने भाग्यां नीलग्रीवाय सहस्राकाशे विचेत अतो यत्त्वा मंदेया संगमः प्रपंचतन्वनस्तोभयोरात्तियोज्जा राजजयः दिशो पराता भगवोपा अवदत्तुसंसारसाक्षतेषु निषेधयाम्बाश्वमस्मनापः विजयङ्करकवतिनौषध्योभारमाभूता अनेशन्तेषु आभूषयति यावे सेविष्टमहस्ते भगवतीनाम् अयास्मान् स्वतत्त्वमेकमया त्रिभुजा नमस्ते स्वाय गायानान्तरायणिष्टमे उपाभ्यां तते नमो भाव्यां तन्मने परिवेदनोरेणस्वामिनः अथो यस्तितवारे अस्मदिभेदम् नमो हिरण्यभावे श्रीनान्ये साञ्जवये नमो नमः मलिकेशेत्रपशोनां पतये नमो नमः सस्मिञ्जराय श्रीमते श्रीनां पतये नमो नमः बभ्रुचाय व्याधिनेत्राणां पतये नमो नमः हरिकेशायोपवीते पुष्टानां पतये नमो नमः रुद्राय तदाविने चेतानां पतये नमो नमः सूताय जायमानां पतये नमो नमः वैदाय पतये विष्णानां पतये नमो नमः क्रीडेवाय जाय कक्षानां पतये नमो नमः वन्दे वायुनां पतये नमो नमः उच्चैः घोषाय कृते नमस्तेनां पतये नमो नमः कृष्णविजाय सतनां पतये नमः नमः सामानाय दिव्यादिनां व्याधिनां पतये नमो नमः कुबाय श्रीले स्त्रीणां पतये नमो श्रीकृष्णमतेतसराणां पतये नमो नमः वचने परिवचने सायुनां पतये नमो नमः निचेरुवे प्रचरारण्यानां पतये नमो नमः श्रीकाव्यौषधां पतये नमो नमः श्रीमद्गोमकञ्चरद्यप्रयुक्तानां पतये नमो नमः श्रीगिरिजाय पुञ्जानां पतये नमो नमः ईश्वरत्माभ्यश्चो नमो नमः आत्माभ्यप्रजालिभ्यश्चो नमो नमः आयश्चन्द्रभ्यश्चो नमो नमः विद्यभ्यश्चो नमो नमः आसीनेभ्यश्चयानेभ्यश्चो नमो नमः समज्ञोजागभ्यश्चो नमो चित्तज्ञोजावद्भ्यश्चो नमो नमः स्वाभ्यस्माभ्यश्चो नमो नमः क्षेकासमलिभ्यश्चो नमः नमः व्याधिनीतिभ्यो विद्यन्तेभ्यश्चो नमो नमः गणाभ्यश्चो नमो नमः कृतेभ्यो प्रसवनेभ्यश्चो नमो गणपतिभ्यश्चो नमो नमः गणपतिभ्यश्चो नमो नमः विश्वरूपेभ्यश्चो नमो नमः महद्भ्यश्चो नमो नमः दिव्याभ्यश्चो नमो गणपतिभ्यश्चो नमो सेनादिभ्यश्चो नमो नमः संग्रहीतृभ्यश्चो नमो नमः कारेभ्यश्चो नमो व्यालेभ्यः
कर्माणेभ्यश्च वो नमो नमः पुण्यसेभ्यश्च वो नमो नमः शनिभ्यश्च वो नमो नमः शब्दश्रुतिभ्यश्च वो नमः ओम वाय रुद्राय नमः सर्वाय नमो नीलग्रीवाय श्रीकंठाय कपर्दिने च युक्तकेशाय नमः सहस्राक्षाय च यततन्वने च नमो गिरीशाय च शिवेष्टाय च नमो वीरुष्टमाय च सुमते च नमो स्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च वर्धने च नमो क्रियाय च प्रथमाय च नमः आचवे च चिदाय च नमः शीघ्रियाय च शीघ्राय च नमः पूर्णाय च वस्तुन्याय च नमः स्रोतक्षाय च दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च कनजाय च नमः मध्यमाय च अगल्पाय च नमो जगन्याय च बुद्धियाय च नमः सौभ्याय च प्रतिपदाय च नमो व्याप्याय च क्षेम्याय च नमो ध्वर्याय च कल्याय च नमः श्लोक्याय च साध्याय च नमो वन्याय च तक्षाय च नमः श्रवाय च आश्रयणाय च सुरताय च नमः शूराय च विदते च नमो वर्मिणे च वरुदिने च नमो विद्विने च कवचिने च नमः सुताय च सुरेणाय च नमो दुन्दुभ्याय च आनन्द्याय च नमो दुष्टरे च प्रमुषाय च नमो भूताय च प्रणेताय च नमो निषङ्गिने च शिवते च नमः भीमे च वेदायुधने च नमः स्वायुधाय च सुरन्वने च नमः कृत्याय च मध्याय च नमः काट्याय च नीताय च नमः सूर्याय च नित्याय च नमः जाम्याय च विसन्ताय च नमः कुब्याय च उज्जाय च नमो वृक्षाय च वृक्षाय च नमो देव्याय च विद्युत्याय च नमः हीत्याय च रव्याय च नमो आद्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः चन्द्राय च विष्णुवाय च नमो ग्रेहधाय च सूर्यग्रहाय च नमो रुद्रे च नीयते च नमो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः देव्याय च पूज्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय च उत्तरणाय च नमः अवतार्याय च नाट्याय च नमः यज्ञाय च मेण्याय च नमः जगत्याय नमः हिरण्याय च प्रमद्याय च नमः किंवशिराय च क्षयणाय च नमः कपर्दिने च पदस्त्रे च नमः भोज्याय च दुर्गाय च नमः दिव्याय च गेज्याय च नमः काट्याय च कल्परेष्टाय च नमः अग्निजाय च दीक्षाय च नमः पागुसव्याय च निरस्याय शिष्याय च रित्याय च नमः लोप्याय च नव्याय च नमः पूर्याय च सौम्याय च नमः परिण्याय च वर्णशुद्धाय च नमः ग्रमाणाय च विरते च नमः विरते च प्रविरते च नमः किरिते च देवानुकूले चिरते नमो चिन्वते नमः निर्मते नमः विपुलेभ्यः रामेन्द्रपदे नरेन्द्रपदेनरोहिता येषां पुरुषाणां येषां वशोनां मातेर्मा भगवो येषां जनामोद याते रुद्रशिवानमो शिवारक्षादेशे शिवारुद्रशिवेशे दयानो मृडदिवसे इमा रुद्राय दवसे कपर्दिने चेन्द्राय प्रमाणे मदिम्ब यदा नश्चमचद्विपदे चतुष्पदे विश्वपट्टग्रामे विनुनाथुरं मृडारुद्रातनो महेश्वरि चेन्द्राय यश्चन्द्रयोश्चन्द्रायते पिता तदश्यामतो रुद्रप्रीतो मानो महान्तमुद्रमानोऽस्मिन् मानो देवितरं मोदमातरं प्रियामानस्तल्वाग्रेभ्यः मानसोके हये मानआयुष्मानोभोष्मानोष्यैश्वर्यः वीरान्मानुग्रमामितो वीरविस्मन्तो नमचावेते आराते भोग्नवपुरुषज्ञे चेन्द्रिकास्मस्मे ते स रक्षाचरादिशदेव प्रोचिता च मशर्म यच्चद्विमराः सुलंगीवानं प्रजन्नवे मोहत्तं ब्रह्म राजरित्रे रुद्रसवानो अन्यते अस्मन्यवन्तुतेना परिणो रुद्रस्य एकर्मणं कृतेशतोर्मद्रगायाः अवस्थिरा भगवद्विष्णुश्चमेध्वोगाय विर्याण्य शिवो न स्मरा भवान् परमे वृक्ष आयुधन्निदाय तत्मोदान आचर्मिना विप्रालिनि विगे नस्तभवान् याते स्वन्यवन्तुताः सहस्राणि सहस्रावस्तवेदयः रासादीशानो भगवपराक्षीणां काकुदे सहस्राणि सहस्रादिभूम्याः तेषां दात्रयोजने धन्वादिकन्मये अस्मिन् महत्यर्णवे परिचये भवादे नीलग्रीवाचलिकण्ठाः सर्वादः हिमाचलाः नीलग्रीवाचलिकण्ठाः लोकपुत्राः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवाः ये भूतानां विधियोषिताः ये नैषुर्यनिवात्रैः ये वधामद्रक्षयस्नायुधिकाः ये तीर्थानि परिहरन्ति ये तावन्तश्च भूयाकुन्दश्च दिशोत्रादस्त्रे येषा कुन्दात्रयोजने वन्दामि समग्रे ये पृथिव्याः ये तरिक्षे ये दिव्ये सावन्नवातो दशदक्षिणा दशपदीच्य दशोत्रे चेतशोद्वास्ते कामवते नमरेस्ते विष्णुये सर्वद्वैतं भोजनं वेदामि ओम नमः शिवाय ओम नमो नारायणाय
त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकम् एते सहस्रमैकं वाचा वृद्धवज्ञायन्तरे साहित्यस्य मायया सर्वान्वेषामहे पृथिवे स्वाहा पृथिवे स्वाहा ओम नमो भगवते रुद्राय मत्रुमे पाहि ओम नमो भगवते रुद्राय पृथिवे स्वाहा सदाशिवो ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवादोति नमः नमस्ते अस्तुतन्वने बाहुभ्यां नमः यादेव ज्योतमा शिवं बभूते नमः शिवाय सूर्याय तोत्यानं तुमडेय यादेव शिवानून दोनापापनाशिनी तयानन्तर्वाशतमयाग्नि संतापचाक्षिणे याविषुद्धि संतास्ते वर्षस्तवे शिवान्द्रिततां परमाय शिवसंजगत शिवे लोचनाग्निजासानामि यथा नन्तरमित्यते मोदमनासदा अद्यवचिता कमलियोषक अयेकस्य सर्वा अन्यमय सर्वा अस्यात्वान्यः सर्वेस्तावपर्णोपुरुषृङ्गला ये चे मातृद्राविदो निशिष्टारात् सर्वैषाकुयेडैमन् सर्वयो सर्वतीरग्रीवौरवः उदयं गोपालकृष्णसिंहदायः उदयं विचारोदानितत्समयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय विनिधये हतो येन सर्वाहं नमः प्रपञ्चरत्नसौभयोरात्म्योच्च याचरेह देशोपरातापनोमः अवदत्तुस्तौतात्राक्षदेशदे निषेधेयानाम्दाशिवसुभ्रामवान् ये चन्दनकपर्तिनौशल्यो मानवाङ्गः अनेशनिर्वेदो आभृशनिर्लते याते हेतुमेन समासेन भोजनः तया मानुषकत्वमेकमया परिभुजा नमस्ते स्वाय कायानन्दाय उवाभ्यां तदे नमो भावभ्यां तदन्ने परिधेलनरायेतनस्मान् कृष्णः असोये श्रीताय स्नेहकम्मा नमो हिरण्यभावे श्रीहान्ये शान्तपदये नमो नमः चेदारिणे शोनापदे नमो नमः सस्मिन्दराय तुषीमते पद्रीनापदये नमो नमः पुरुषाय विद्यादिदीनानापदये हरिदेशायोपवीतने पुष्टानापदये नमो नमः भवस्य एके जगदापदये नमो नमः रुद्राय गदावती श्रीतानापदये नमो नमः सूर्याय ध्यायनापदये नमो नमः द्वैतानापदये वृक्षानापदये नमो नमः त्रिणयवाणिजाय कक्षानापदये नमो नमः देवायुरनाय श्रीनापदये नमो नमः उच्चैकोराय पद्रीनापदये नमो नमः कविताय भगवते सतनापदये नमः वासावालाय व्याधिनीनापदये नमो नमः तद्वाय शङ्किने श्रीनापदये नमो शङ्किने श्रीमते तस्करानापदये नमो नमो वञ्चते परिवञ्चते स्थाणुनापदये नमो नमो निषेधमे परिचरायारण्यानापदये नमो नमः नमो नमो शिवद्गौदकैकरकवृन्दानापदये नमो नमः श्रीगिरिचराय कुञ्जानापदये नमो नमः शिवद्गौदर्माभिभ्यश्चो नमो नमः आदन्वाणीभ्यः यशस्याभ्यस्सवो नमो नमः सिद्धाभ्यस्सवो नमो नमः दशयानेभ्यस्सवो नमो नमः सुभद्रजागभ्यस्सवो नमो नमः श्रीतद्गौदाभ्यस्सवो नमो नमः समाभ्यस्समापतिभ्यस्सवो नमो नमः श्रेभ्यस्सवो नमः नमः व्याधिनेभ्यो विद्यन्तेभ्यस्सवो नमो नमः गणाभ्यस्सवो नमो नमः प्रचवदेभ्यस्सवो नमो नमः गानेभ्यो गातुभ्यस्सवो नमो नमः गणेभ्यो गणेभ्यस्सवो नमो नमः विलोमेभ्यो सर्वमेभ्यस्सवो नमो नमः महद्भ्यस्सवो नमो नमः सेनाभ्यस्सवो नमो नमः रत्नभ्यस्सवो नमो नमः रक्षभ्यो भयानेभ्यस्सवो नमो नमः कुलालेभ्यः कर्माणेभ्यस्सवो नमो नमः युधिष्ठिरेभ्यो दिशादेभ्यस्सवो नमो नमः शुक्रभ्योऽभ्यस्सवो नमो नमः मृगयुभ्यस्तनेभ्यस्सवो नमो स्वभ्यस्वतिभ्यस्सवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपते च नमो नीलग्रीवाय च श्रीगन्धाय च नमः कपर्दिने च विष्णुकेशाय च नमः सहस्राक्षाय च सकन्दने च नमो गिरीशाय च शुभेक्षाय च नमो नीलकण्ठवाय च समने च नमो स्वाय च वामनाय च नमो प्रदे च मत्स्यसे च नमो वृद्धाय च समर्दने च नमो प्रियाय प्रथमाय च नमः आचरे च आचराय च नमः शीघ्राय च शीघ्राय च नमः पूर्याय च शून्याय च नमः स्रोतस्याय च धीराय च नमः ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च प्रजाय नमः मध्यमाय च पुत्राय नमो जगन्याय बुद्ध्याय नमः सौभ्याय च नित्यल्याय नमः याम्याय च चैन्याय नमः सूर्याय च कल्याय नमः भोग्याय च अवसाद्याय नमः वन्द्याय च कक्षाय नमः श्रवाय नमः आदिशयनाय च आशीर्वाय च मुशूराय च पुष्करे च नमः वर्मिणे च वरबुद्धिने च नमः विद्धिने च वचने च नमः सुताय च सेनाय च
नमो दुन्दुभ्याय च धन्याय नमः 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 दुर्गाय च प्रेताय च नमः दिशैसिने ते सुमते नमः स्तेने ते चाजुरे नमः स्वाहाय सुत्याय च मत्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च खरस्याय च नमः नाट्याय च वैशंताय च नमः भूभ्याय च वज्राय च नमः वश्याय च वश्याय च नमः वीर्याय च विद्युत्याय च नमः विद्याय च तप्याय च नमः वाद्याय च देश्याय च नमः वास्तुभ्याय च वास्तुपाय च नमः सोमाय च दुर्गाय च नमः इंद्राय च नमः शंकाय च भगवते च नमः उग्राय च देवाय च नमः उग्रे उठाय च दोने उठाय च नमः हरियते च नमः उच्चैराय च नमः साराय नमः शंभवे च नमः शंकराय च महेश्वराय च नमः शिवाय च चौधराय च नमः शेषाय च पूजाय च नमः कार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आकार्याय च लाभ्याय च नमः शक्याय च लेण्याय च नमः सिद्धाय प्रभाव्याय च नमः हृदयाय च प्रपत्याय च नमः किंचाय च क्षयणाय च नमः कपर्दिने च लक्ष्मे च नमः कृष्याय च नमः स्कल्प्याय च केशाय च नमः काट्याय च दम्परेशाय च नमः आदित्याय च नमः कांसुजाय च प्रेयसाय च नमः शिष्याय च हरित्याय च नमः लोभ्याय च लोभ्याय च नमः भूम्याय च सोम्याय च नमः कल्याय च निशियाय च नमः ब्रह्माणाय च ये च नमः आग्रते च प्रकटिते च नमः विष्णुदेभ्यो देवानाग्रेभ्यो नमः विष्णुदेभ्यो नमः विष्णुदेभ्यो नमामि उत्केभ्यः तेषां पुरुषाणां तेषां वशोनामावे मानवमावे नमः यारे रुद्रशिवात्मनुष्वासाविः शिवारुद्रजया रामजीवये हिमारुद्राय रोचय नमस्ते चिल्लीलानामे मतिम्मा यथा नैषमपदे चतुष्पदे विश्वं पुष्टंग्रामे अस्मिन्नामम्मा नडानो रुद्रोमे धीराय मचाये यश्चंचयोश्चमराय तदशामरमणीयो मानो महान्तमानो अर्वकमानो शब्दकमानो चिदम्म मानो देवि धर्मोदमात्रं दयामानस्तर्वोत्तरेशः मानस्तोकेतने मानो घोषमानो श्रेष्ठेशः वीरान् मानो रुद्रभामितो मुनिर्भक्षमितो नमशाविजेक्षे आराधे गोकामपुरुषे धीराय सुब्रह्मण्ये ते अस्तु रक्षा चिरोदिचिरदेवोपगदाचिदश्वरमेशन्मता तुहे सुदण्डदैवान् प्रगन्ध भीमोपद्रुद्रं विडाचरिते दस्वानो न्यन्ते अस्मरिव बन्धेनाः परिणो रुद्रस्य करुणन्तु परिधेशस्य पदकदाः परमे वृक्षाय वन्दिताय कृत्यवसानाचर्यामि विकिरीत विलोकितमस्ते अस्तु भगवः शास्त्रे सहस्राणि सहस्रा बाहुतरवैया सहस्रामीशानुपराचीनामुखाग्ने सहस्राणि सहस्राणि एषा पुंसास्त्रियोजनिमध्यानि अस्मिन् महत्कर्णवे अन्तरिक्षे भवादे नीलग्रीवासिखण्डा सर्वादराः नीलग्रीवासिघण्टा चोपोरुद्रापश्चिताः ये वृक्षेषु सप्तञ्जरा नीलग्रीवारोहिणाः ये भूतानां पृथिव्यां ये अन्येषु विद्यन्तेषु कार्याः हे पथां प्रतिरक्षयैर्मलायुधा ये तीर्थानि प्रचरन्ति सखावन्तो निशृङ्गिणः य एतावन्तः शव्यागुकस्य दिशोत्रादस्तर तेषागु सहस्रयोजने मुदन्तानि नमसे नमः रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्यन्तामन्नम्भो वर्षमितवस्ते दशप्रदेशे ऋष्वादेशे दशस्वास्ते नमस्ते तेयं विष्णो यत्तनोत्ते कृतभोजं देवामि ॐ नमः शिवाय ॐ नमो नारायणाय त्र्यम्बकं यजामहे सुगन्धिं ध्रुवारुपमन्थनामृतों जीवामृतात् येते सहस्रकपवाशां चौरकायन्वे कालेजस्य वायुः सर्वनुमिदामहे तदेव स्वाहा तदेव स्वाहा ॐ नमो भगवते रुद्राय स्मे मन्त्रे पाहि ॐ नमो भगवते रुद्राय स्मे मन्त्रे स्वाहा तदा शिवो ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्योऽस्ते नमः नमस्ते अद्भुतगणे बाहुभ्यां नमः या देश शोधवान् स्वं बभूवते नमः शिवाय सर्व्याय कल्याणं या दे रुद्र शिवा तनोरभुरापमकाशिनी दयानस्तरुवाशन्तवयाग्निसन्दासादसि या निसंगिरसन्दास्तेभ्यः विवान्नतां कुर्माणि सेवसंगरः शिवेन चात्वाग्निजातामसि यथा सर्वमिच्यते मौसमनासक अद्योजनविप्राप्नोतिविरोचसो अयि दुष्सर्वान् सर्वाः अजव्यस्तांगो वर्णतुन्द्रसंगरः देशे मा रुद्रादिकसिंहासवैषाभुवेदैमय असव्योत्पत्तिनिरग्भोगणः
उदयं भवात् संसुताय उदयं विश्वावतारसंसौकयाज्ञः नमो नीलग्रीवाय सहस्राचार्य विदुषेत अतो ये अच्युतत्वामतेभ्यो नमः प्रपञ्चधर्मणस्वयोराज्ञः याचदेशोपराताभूमः अवदकृतं निषेधयन्त्राकाशवोधसमरामवान् ते चन्द्रनुक्तवद्भिरोक्षयोवानमामुक्ता अनेशनञ्चेशवा आवृतनिजन्मदे जाते हेतुमेनुत्तमास्ते बभूवनः तया अस्मान् विशकत्वमेकमया परिभुज नमस्ते अस्वाय गायानाथकाय नरेणे उभाभ्यां तते नमो भावभ्यां तन्मने हरिते तन्मनो एतदस्मान् विशदः अथो यश्रितवास्मिने नमः नमो हिरण्यवावदे सेनान्ये शान्तिपदे नमो नमः हरिणे श्रीकृष्णापदे नमो नमः तस्मिञ्जराय श्रीमते कृष्णापदे नमो नमः नानापदे नमो नमः हरिकेशायोपवीने पुष्टानापदे नमो नमः पदे नमो नमः पुत्राय तदापि क्षेत्राणापदे नमो नमः सूत्राय जयनापदे नमो नमः नुहिराय स्तपदे दक्षाणापदे नमो नमः मंत्रियाय दक्षाणापदे नमो नमः वन्दे वाग्दाय शनीनापदे जय घोषाय वन्दे देवतीनापदे नमो नमः कृष्णवीराय दावते सत्वनापदे नमः नमः सामानाय व्याधीनापदे नमो नमः कुवाय शङ्गे श्रीनापदे नमो नमः निशङ्गिने श्रीमते तस्कराणापदे नमो नमः भुजते परिवञ्चने सायूनापदे नमो नमः परिचरायारण्यानापदे नमो नमः श्रुतायुधापदे नमो नमः स्मद्योलकञ्चरद्रव्यनापदे नमो नमः श्रीगिरिकायपदे नमो नमः सुमद्गोदन्माविदेशवो नमो नमः आतन्मान् प्रध्यानेभ्यश्चवो नमो नमः आयश्चर्गौर्येभ्यश्चवो नमो नमः शक्तिभ्यश्चवो नमो नमः आसीनेभ्यश्चयानेभ्यश्चवो नमो नमः समद्रोजानेभ्यश्चवो नमो स्त्रीष्टद्रोजावद्भ्यश्चवो नमो नमः स्वाभ्यस्वापदिभ्यश्चवो नमो नमः जयश्चवो नमः नमः विद्यार्थीभ्यश्चवो नमो नमः गुणाभ्यश्चवो नमो नमः प्रसेभ्यश्चवो नमो नमः भ्रातेभ्यश्चवो नमो नमः गणेभ्यश्चवो नमो नमः विलोपेभ्यश्चवो नमो नमः महद्भ्यश्चवो नमो नमः विद्योतेभ्यश्चवो नमो नमः भगवतीभ्यश्चवो नमो नमः सेनाभ्यश्चवो नमो नमः क्षत्रभ्यश्चवो नमो नमः क्षत्रभ्यश्चवो नमो नमः कर्माणेभ्यश्चवो नमो नमः पुण्यश्चेभ्यश्चवो नमो नमः शुक्रभ्यश्चवो नमो नमः प्रभेभ्यश्चवो नमो नमः नमो भवाय रुद्राय नमः सर्वाय नमः नमो नीलग्रीवाय श्रीकण्ठाय परिणेतुम्योगजेशाय नमः सहस्राक्षाय सहस्रतन्मने नमो गिरिशाय नमो वीरुष्टवाय केशवने नमः स्वाय नवामनाय नमः प्राज्ञे समश्रीयते नमः वृद्धाय सौरध्वने नमः क्रियाय प्रथमाय नमः आशेताय नमः शीघ्राय शीघ्राय नमः पूर्णाय च सम्याय नमः स्रोतस्याय सत्वेभ्याय च नमः श्रीशाय नमः पूर्वजाय च परजाय नमः मध्यमाय च प्रविष्टाय नमः जगन्याय च मध्याय नमः सौभ्याय च प्रतिशर्याय नमः याम्याय च क्षेम्याय च पूर्वर्याय च कल्याय नमः शौर्याय च शान्याय नमः अन्याय च भक्षाय नमः श्रवाय प्रतिशराय नमः आश्रेणाय च श्रुताय नमः शूराय च गते नमः गर्भिणे च वरुणे नमः विभिन्ने नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो विष्णवे च प्रभुषाय च नमो भूताय च प्रीताय विघ्ने श्रीमते समतीघ्ने च वेदान्तिने च नमः स्वाध्याय च सुगन्धने च नमः सुजाय च पद्याय च नमः भाग्याय च निभ्याय च नमः सूद्याय च नरस्याय च नमो नाद्याय च विक्षुब्धाय च नमः भुव्याय च वज्याय च नमो वस्याय च वस्याय च नमो वेद्याय च विद्युक्ताय च नमः ईद्याय च कप्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च नमः सुमाय नमः सोमाय च रुद्राय च नमः स्ताम्राय च अरुणाय च नमः शङ्काय च स्मृतये च नमः उग्राय च भीमाय च नमः अग्रे वृथाय च दूरे वृथाय च नमः अन्तरे च पीयते च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः श्रीताय च पूर्याय च नमः पार्याय च आर्याय च नमः प्रकरणाय च उत्तरणाय च नमः आकार्याय च दार्याय च नमः शक्याय च तेज्याय च नमः चक्रत्याय च प्रभात्याय च
नमः हिरण्याय च प्रमद्याय नमः विभूषिताय दक्षिणाय नमः कमलदेय पुरस्ते नमो गोष्ठाय विभूषाय नमः कल्प्याय च ज्येष्ठाय नमः काट्याय च तत्परेष्ठाय नमः आरुणेयाय निवेद्याय नमः पावसव्याय च नजस्याय नमः शुष्याय च रित्याय नमः लोभ्याय नमः पूज्याय च शून्याय नमः परिण्याय च वर्णशताय नमो मुकरमाण विघ्नते च नमः किरते च प्रकृते च नमो किरीतेभ्यो देवानां गुरुदेभ्यो नमो विष्णुतेभ्यो नमो विष्णुते नमामि नमामि उत्तेभ्यः द्रावेन्द्रदास्ते हरिब्रह्मिणोऽयः एषा पुरुषाणाम् एषा पशूनाम् आदेमा रूपम् एषा वेदनामसा याते रुद्रशिवा तनो शिवा रसावेशे शिवा रुद्रस्य वेशे जलानो लयसे इमा रुद्राय तमसे कमदने क्षेत्रेयाय प्रभाणे प्रतिमा यदा शमसद्दिवसे चतुष्पदे विश्वं वैशङ्ग्रामे अस्मिन्नामः विलानो रुद्रोमेश क्षेत्रेयाय नमसामे यस्य चयो समुद्रायेता सामप्रपीतो मानव महान्तमानव हरभगवानं संतमानं शिवं मानव वेपितरं मोदमातरं प्रियामानस्तमोन्त्रिषा मानस्तोते तले मान आयुष्मान उपोषमान वश्रेष्ठिषा वीरान् मानोत्तमाभितो विराविसर्गमसाविवे आराधे गुणोत्तमोक्षणे जयधीराय सुनमस्ते ते अस्तु रक्षाजनो देवो भूमिराजमस्ते यत्कथा पुरे सुसंगर तवदेवान प्रगतमे मोहतु कर्म ब्रायते रसवान निर्भय सके बहुदीनाः परिणो रुद्रसे एकमणं कुदिते सत्रमत्रगायवाः अवस्थिराम भवद्वेस्तनस्यमेव तोकायर्याण्डया हेदस्तमजवलमशमोदत्सुनाभव परमे रुचाय गम्याय मोदान आचरविनाशमित्ताते विगिरिरकरोमस्य सद्गुणोः याते सहस्रगुणे कर्मस्तमे पञ्चदाः सहस्राणि सहस्रामावस्त्रमेतया तासामीशानोपराजिनामुखामते सहस्राणि सहस्रावृत्तानि भूम्याः तेषां सहस्रवचननिबन्धान्कल्पसे अस्मिन् महत्यर्णवे यत्तरिक्षे भवामि नीलग्रीवाचनिकण्ठाः शर्वादः समाजनाः नीलग्रीवाचनिकण्ठाः मगोत्राश्राः ये रक्षेशकपिञ्जरा नीलग्रीवायोषा ये भूतानामधिपयोषिकास्तपन्ना ये हलेषु विजनिर्मातेषु ये प्रधानमन्त्रिक्षयकदायुधा ये तीर्थानि प्रचलति सभावन्तो विष्णुना ये एतावन्तस्य भुजाभूतश्च दिशोऽग्रादश्चने येषां सहस्रयोजने वदनानि कल्पसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दश प्रदीचे दशोदीचे दशोद्वाते नमस्ते नो देशवाय भोजं भेदामे ओम नमः शिवाय ओम नमो नारायणाय त्र्यंबकं यजामहे सुगन्धे पुष्टिवर्धनम् ब्रुवाल्मे उपजनान् मृतों श्रीयमामृतात् येते सहस्रमेकं पाशामृतसमुद्राय नमे तानि यस्याय सर्वाणि विजामहे प्रचवे स्वाहा ओम नमो भगवते रुद्राय मध्यमे पाहि ओम नमो भगवते रुद्राय मध्यमे स्वाहा सदा शिवोम ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्योश्वरेमा नमस्ते अस्तु तन्मये भाव्यां तते नमः या देश शिवतमा शिवं भगवते नमः शिवासरव्याय त्वया त्वया या एल्लू कार्तिक टी या संतवया संताचासि या संतमराजदेवसस्ते शिवाय तथा गुणानो देवो तथा शिवे तथा सर्वविचारे मधुसमनासना अदेवोत्तमतां कमोदेयोत्सव हे कुशलवान् जपयत् सर्वास्यां दान्यां अदव्यतां अर्णाकमप्रसमकरा ये जयमानुरुद्रा अविदोदिक्षुधाता प्रचोदेशा भूमेन धीमहे असौर्यौ सर्पदीरभिभोजोयनः उदेनं गोपादसन्नवसन्नमार्गा उदेनं विश्वाभूतानि दृष्टोमयाज्ञः नमो त्वयेदेवाय भाग्याय मेदसे अदोये अस्तत्वानोहं तेभ्यो नमः नमोञ्चनङ्गनस्मोपयोदात्मयोज्जा याचते हस्तैषवपराणां अवतत्किरणस्तु सहस्राक्षिणते निषेधकल्याणामुदाशुभोनस्फुनाभवा विजयन्दनकपतिनां शल्योपाणवामुदा अनेशन्दस्येषवामनश्चिन्तये याते हेतुमेष्टवाते भगवते नमः तयात्मा विसरस्वमया परिजा नमस्ते अस्वाय नमस्ते उपाभ्यां तते नमो बाहुभ्यां तवन्मे परिजे नमः अतोये चित्रभारे नमस्ते नमः श्रीसंभवे नमः
नमस्ते विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय शंकराय श्रीमन्महादेवाय नमो हिरण्यवाय श्रीनान्ये शांतपतये नमो नमः वृक्षेभ्यो हरिकेशनामपतये नमो नमः सत्पिंजराय श्रीमते पतीनामपतये नमो नमः कपिलाय विद्याधरे नामपतये नमो नमः हरिकेशाय प्रीतिने पुष्टानामपतये नमो नमः पुष्येभ्ये जगन्नामपतये नमो नमः रुद्राय तथाविशेषेश्वरानामपतये नमो नमः सोदाय नित्याय नमो नमः रोहिताय समये वृक्षाणामपतये नमो नमः देवाय पक्षाणामपतये नमो नमः देवाय सुनीनामपतये नमो नमः उच्चैर्गोराय देवपतीनामपतये नमो नमः उत्तरीयाय सत्वनामपतये नमः नमस्कारमानाय दिव्याध्यात्रिनामपतये नमो नमः प्रभुवाय श्रीने श्रीनामपतये नमो नमः शक्तिजय श्रीमते अस्करानामपतये नमो नमः मंजरे परिमंजरे सायुनामपतये नमो नमः निजयवे परित्राणानामपतये नमो नमः सुराविद्यादिवागुणर्गामस्तनामपतये नमो नमः स्मद्योनामपतये नमो नमः श्रीजय विद्याय पुंसानामपतये नमो नमः ईश्वरद्योतत्माहित्वस्य नमो नमः आत्मानेभ्यः नमो नमः आयच्छद्गाभ्यः नमो नमः सद्योनिभ्यः नमो नमः आदिनेभ्यः नमो नमः सुमद्योजागभ्यः नमो नमः तिष्ठद्योदावभ्यः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमः अश्रेभ्यः नमः व्याधिनेभ्यः नमो नमः नमो नमः प्रत्येभ्यः नमो नमः प्राणेभ्यः नमो नमः गणेभ्यः नमो नमः विलोपेभ्यः विश्वलोपेभ्यः नमो नमः महद्भ्यः नमो नमः दिव्यदेभ्यः नमो नमः नमो नमः सेनाभ्यः नमो नमः संग्रहेभ्यः नमो नमः दशभ्योऽधिकारिभ्यः नमो नमः कुलालेभ्यः कर्मालेभ्यः नमो नमः पुलिसेभ्यः नमो नमः इकसभ्योऽधिकारिभ्यः नमो नमः गणेभ्यः नमो नमः शभ्यः नमः नमो भवाय चतुर्द्राय नमः सर्वाय नमः नमो नीलग्रीवाय शिखरिकाय नमः करोतीय नमः सहस्राक्षाय चक्रधरे नमो गिरिशाय गिरिशाय नमो वेणुष्ठाय चेष्मते नमः स्वाय नमो बृहते चवस्ये नमो वृद्धाय सौरभे नमो मध्याय समाय नमः शेषाधिकाय नमः शीघ्राय शीघ्राय नमः पूर्णाय नमः स्वज्ञाय नमः स्वकस्याय दीर्घाय नमः येषाय नमः पूर्वजाय नमः प्रजाय नमः मध्यमाय नमः वैभाय नमः जगन्याय बुद्धियाय नमः योगाय नमः सर्याय नमः याम्याय चक्षेयाय नमः पर्याय कल्याय नमः लोकाय नमः साम्याय नमः प्रज्ञाय रक्षाय नमः सर्वाय सवाय नमः आशुषेणाय शाश्वताय नमः शूराय नमः विधाने नमः वर्णे नमः कोचे नमः सुताय नमः सेनाय नमो दुर्गाय नन्याय नमः विष्णवे पुरुषाय नमः दूताय प्रेयाय नमः शंकरे सुमते नमस्ते वेदाय नमः स्वायुवाय तन्मने नमः सुजाय नमः काट्याय दीप्याय नमः सूर्याय सरस्याय नमः नाट्याय विशन्ताय नमः कोराय रामत्याय नमः वर्षाय रामस्याय नमः वेद्याय विद्युत्याय नमः गीत्र्याय तप्याय नमः वाक्याय रेष्म्याय नमः वास्तव्याय वास्तवाय नमः सोमाय नमः नमस्ताम्राय अरुणाय नमः शताय नमः उग्राय भीमाय नमः देवाय दूरेभ्याय नमः अंतरे धर्मे नमः वृक्षेभ्यो नमः स्ताराय नमः शंभवे नमः शंकराय नमः स्कराय नमः शिवाय शिवराय नमः देवताय पूजाय नमः पार्याय वार्याय नमः प्रकरणाय चोकरणाय नमः आज्ञाय काज्याय नमः सत्याय तेज्याय नमः शिवकाय नमः हिरण्याय तपस्याय नमः त्रिगुणाय दक्षिणाय नमः कवर्धने नमः नमः घोष्याय नमः नमः तैजाय नमः काट्याय
गणेशाय नमः विद्याय गणेशाय नमः पार्वत्याय गणेशाय नमः श्रीशाय गणेशाय नमः गौराय गौराय नमः भूर्याय सूर्याय नमः पर्याय पर्णसिद्धाय नमः ब्रह्मणाय साधिकाय नमः जगते न प्रकृते नमो मंदिरे देवानां कुले नमो विष्णुके नमो विष्णुके नमो आनंदे नमो आनंदे ग्रामे गणपते गणपतिया येषां पुराणां येषां पुराणां माधेर्मानोमये शान्तिजनाः यारे विश्वात्मो शिवामेश्वरि शिवात्रस्य श्रीप्रियामानये हिमालुद्राय अक्षयपतिगे क्षत्रियाय प्रवरामि यदा विश्वसत्यपदे चतुष्पदे विश्वसंग्रामे अस्मिन्नातनं पुराणो रुद्रो मे क्षत्रियाय नमस्ते यश्चञ्चयो समुद्राय पिता तस्यामलवन्तरप्रेयो मानो महान्तपमानो अद्भुतमानमुक्षन्तमानो शिरम्ब मानो वेदिकरमोदमात्रं प्रियाः सर्वोत्तरेतः मानसो वेदने मानहाय शिवानो भोष्मानो विशेषणीता वीरान्मानो ग्रहामि सौभगे विश्वतो वसामिने आराते गोकान्तपुरुषक्रे क्षत्रियाय स्मरक्षेदे अस्म रक्षाजनो जितदेव पुरुषराजनश्चर्मयच्छतिपदाः यास्ते शास्त्रको हेक्ष्यमन्त्रज्ञामन्त्रा सहस्राणि सहस्रतामा भूतवेना यासामि शामामुनासि नामाग्नि सहस्राणि सहस्रयोगत्रादि भूम्याः तेषागो सहस्रयोगदेवतन्वान्तरुषि अभ्यवाचरणवे तरिष्ये भवानि नीलदेवाश्रीगन्धाः सर्वासहस्रमाचना नीलदेवाश्रीगन्धादिवमो रुद्रावश्रिताः ये रक्षेषु लभ्यजरा नीलदेवाविनोदिताः ते बोधानामुदिप्रयोगशिखासकपदिनः ये अन्येषु विद्यन्ते वार्तेषु नरोज्ञानम् ते बलाम्बुजक्षे अयुधायुधाः ते तीर्थानि प्रचरन्ति देशावन्तो निषग्नः जय एकावन्तश्च भूयावन्तश्च विदारुद्राग्नस्ते तेषामो सहस्रयोजने वदन्मानकृतमुचे अमोग्रे ज्योतिर्विद्यामि तदिक्षे दिव्ये सामन्तभातो कृष्णं नमस्ते ज्योतिषप्रादीर्घदक्षिणाचक्री चेतसोदी चेतसोपादे नमस्ते नमृणयन्तु गेयं कृष्णाय शराभे नमो नमेदामि ॐ नमः शिवाय ॐ नमो नारायणाय सर्वो वै रुद्रस्तस्मै रुद्राय नमोऽस्तु पुरुषो वै रुद्रस्तस्मः नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं चेतो सर्वो रुद्रस्तस्मै रुद्राय नमोऽस्तु तद्रुद्राय प्रचेतसे मीनसमाय तम्यसे भोजे मशन्नममुदे सर्वो रुद्रस्तस्मै रुद्राय नमोऽस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव पुष्टिमहामृतात् सरस्वते नामसेन सत्यं परं ब्रह्म पुरुषं कृष्णमिन्दरम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नमो हिरण्यवामे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यदेवाय मापदे विश्वदये नमो नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे नमस्कार भगवाय नमः वामदेवाय नमो नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलेकरणाय नमः कलेकरणाय नमः बलाय नमः बलसमुद्राय नमः सर्वभूतगमनाय नमः मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसंग्रेभ्यो नमस्ते अच्युतरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मादिमच ब्रह्मणादिमच ब्रह्मा मे हस्तदा ओम यो रुद्र अग्नव्या अक्षय अवशिष्यो रुद्र विचाभवनादिमे सतत्वे रुद्राय नमः ब्रह्मात्मनाम नमस्कृत्य योनजायो अस्तिकस्यता प्रशयो तब्दो निर्विघ्नस्ते कस्ते नेतं पूर्णं पुरुषे सम्पन्न ये शास्त्रमि संपादः जोमध्याय हन्तवे तानि यज्ञस्य वायुजा सर्वानमे नामे प्रजवे स्वाहा ओम नमो भगवते रुद्राय मे उत्तमे पाहि ओम नमो भगवते रुद्राय मे मध्यमे स्वाहा सदा ओम अग्नाविनाशनाय वायश्चमे प्रथमश्चमे प्रियतिश्चमे कृतिश्चमे ज्येष्ठश्चमे करश्चमे करश्चमे लोकश्चमे श्रावश्चमे कृतिश्चमे ज्योतिश्चमे सुमश्चमे प्राणश्चमे पानिश्चमे ज्ञानश्चमे कृश्चमे चित्तञ्चमादितञ्चमे वाक्यमे मनश्चमे चक्षुश्चमे श्रोत्रञ्चमे दक्षश्चमे मलञ्चम ओजश्चमे सहस्रम आयुश्चमे आत्माचमे तनोश्चमे शर्मचमे वर्मचमे दारिचमे सारिचमे मनोश्चमे देहानिचमे देहचमे मध्यश्चमे पापञ्चमे मध्यमे पञ्चमे देहाचमे महिमाचमे महिमाचमे प्रतिमाचमे भग्नाचमे श्राहुयाचमे रुद्रञ्चमे प्रतिष्ठमे सज्जाचमे जगश्चमे धनश्चमे वशश्चमे द्विजिश्चमे क्रीडाचमे मोदश्चमे जातञ्चमे जनिष्यमानञ्चमे सूकञ्चमे सुकृतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यश्चमे सुकञ्चमे सुपतञ्चमरुद्धञ्चमरुद्धिश्चमे क्लद्धञ्चमे क्लद्धिश्चमे भतिश्चमे सुभतिश्चमे चञ्चमे मयश्चमे प्रियञ्चमे कामश्चमे कामश्चमे सौमनसश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे त्रयश्चमे यत्ताचमे तत्ताचमे चेरश्चमे कृतिश्चमे विश्वञ्चमे महश्चमे संविश्चमे चातुश्चमे सोश्चमे सौश्चमे श्रीरञ्चमे दयश्चमनुतश्चमे अनन्तश्चमे यक्षञ्चमे नामयश्चमे जीवातुश्चमे दीर्घायुत्वञ्चमे नमित्रञ्चमे भयञ्चमे ध्वञ्चमे श्रेयञ्चमे सुषाचमे सुदिनञ्चमे भोजमे भोगदाचमे भयश्चमे कृतञ्चमे कृतञ्चमे मधुचमे लक्ष्मीश्चमे सवेदिश्चमे कृतिश्चमे वृद्धिश्चमे चैत्रञ्चमे रीश्चमे रायश्चमे पुष्टञ्चमे पुष्टिश्चमे विभुजमे प्रभुजमे बहुजमे भूयश्चमे पूरञ्चमे पूरतरञ्चमे क्षुतिश्चमे पूरवाच्चमे नञ्चमे क्षुच्चमे व्रीहयश्चमे यवाच्चमे मायाच्चमे लाच्चमे उग्राच्चमे फल्वाच्चमे गोधूमाच्चमे मधुराच्चमे प्रियङ्कवच्चमे नमश्चमे श्रावकाच्चमे दीवानाच्चमे अल्पाच्चमे वृत्तिकाच्चमे हृदयच्चमे कर्मचाच्चमे शिखदाच्चमे वेदश्चमे धीपञ्चमे द्रवश्चमे शावञ्चमे लोहञ्चमे कृष्णमहापश्चमे विभुदश्चमोदयश्चमे कृष्णवच्चञ्चमे कृष्णवच्चञ्चमे ग्राम्याञ्चमे पशवान्याश्चेन कल्पन्दः वित्तञ्चमे विद्युश्चमे भूतञ्चमे भूतिश्चमे मधुचमे मधुदिश्चमे कर्मचमे शक्तिश्चमे तच्चमेवश्चमे इतिश्चमे कलिश्चमे अग्निश्चम इन्द्रश्चमे सोमश्चम इन्द्रश्चमे सविताचम इन्द्रश्चमे सरस्वतीचम इन्द्रश्चमे पूषाचम इन्द्रश्चमे बृहस्पतिश्चम इन्द्रश्चमे मित्रश्चम इन्द्रश्चमे वरुणश्चम इन्द्रश्चमे त्वष्टाचम इन्द्रश्चमे धाताचम इन्द्रश्चमे विष्णुश्चम इन्द्रश्चमे विष्णुचम इन्द्रश्चमे मरुतश्चम इन्द्रश्चमे विद्युश्चमे देवा इन्द्रश्चमे पृथ्वीचम इन्द्रश्चमे सरश्चम इन्द्रश्चमे यौश्चम इन्द्रश्चमे विषश्चम इन्द्रश्चमे मोक्षाचम इन्द्रश्चमे प्रजापतिश्चम इन्द्रश्चमे भूषश्चमे लक्ष्मीश्चमे दाभ्यश्चमे पतिश्चमे गङ्गाचमे नवाचमे मैत्रावरुणश्चमहाश्विनश्चमे प्रतिपस्ताश्चमे शुक्रश्चमे मध्येचम आग्रेयश्चमे वैश्वदेवश्चमे ध्रुवश्चमे मैत्राश्चमे इन्द्राश्चमे वैश्वदेवश्चमे अरुत्पलयाश्चमे माहेन्द्रश्चमे आदित्यश्चमे सावित्रश्चमे सारस्वती
सुनश्च मे ओष्णश्च मे पार्थेवश्च मे आर्योजनश्च मे ईश्वरश्च मे वैश्च मे वेदिश्च मे तिष्ठियाश्च मे कृतश्च मे स्फुताश्च मे कावाश्च मे स्वरवश्च पौरवाश्च मे भुवनश्च मे द्रोणकलशश्च मे वायुव्याश्च मे भूतभृश्च महासमयश्च महाग्निश्च मे अभिद्धाश्च मे ग्रहाश्च मे ततश्च मे पुरोधाश्च मे वयश्च मे ममतश्च मे कुलाकारश्च मे अग्निश्च मे गर्भश्च मे खश्च मे सूर्यश्च मे प्राणश्च मे गमेशश्च मे पृथिवीश्च मे दितिश्च मे दितिश्च मे ज्योश्च मे चत्वरेन्द्रयो विषश्च मे यज्ञेन कल्पन्तामृश्च मे सामश्च मे स्तोमश्च मे यजुश्च मे दीक्षाश्च मे नमश्च मरुतश्च मे प्रदश्च मे होराज्यो वृष्ट्या बृहत्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवीश्च मे नित्यवाश्च मे नित्योहीश्च मे पञ्चावीश्च मे पञ्चावीश्च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तुल्यवाश्च मे तुल्योहीश्च मे पष्टवाश्च मे पष्टौहीश्च मे उक्ताश्च मे वशाश्च मन्मवश्च मे वेहश्च मे नट्वाश्च मे धेनुश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादशमे तिस्रश्चमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतितमे त्रयोविंशतितमे पञ्चविंशतितमे सप्तविंशतितमे नवविंशतितमे एकत्रिंशत्तमे त्रयत्रिंशत्तमे चतुर्दशतमे षोडशतमे द्वादशतमे षोडशतमे विंशतितमे चतुर्विंशतितमे विंशतितमे द्वात्रिंशत्तमे षट्त्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे चत्वारिंशत्तमे पाञ्चश्च सुवश्च विष्णुश्च भुवनश्च भुवश्चाधिपतिश्च ॐ विनाशे मनोयज्ञेन बृहस्पतिरुक्तामदानि समुद्धशन्तिष्ठे देवाः प्रतिभिमा मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमनि देवेभ्यो ब्रह्मा देवा अवन्तु शोभाये ॐ शान्ति शान्ति शान्तिः ॐ दक्षयोरारुणीमहे गातुयज्ञाय गातुयज्ञवने दये सर्वान्वेभ्यः शन्नोऽस्तुतिपदे शन्नोऽस्तुतिपदे ॐ शान्ति शान्ति शान्तिः ॐ तान्तये शापूर्णा सहस्रास्कसहस्रवा तमोनिर्विश्वतो कृत्वा अद्यदितदशामुदम् पूर्णैवेद्युमनम् यद्भूतयच्छोभ्यम् उदामृतत्वस्येषाः यदन्नेनातिलोके एतावानस्य महिमा अदोऽध्यायाकुश्चपूरुषः आलोकोऽध्यविश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादूर्ध्वौ पुरुषः पादोऽध्ययापदान् पुनः नमो विष्णुव्यक्रामत् साशनाशनैरभि तस्मात् विराजो अधिमोषः प्रजातोऽत्यविशः पश्चात् गोनिमतो पुनः यद्गुरुलेन विलाः देवायज्ञवतन्वता वसन्तो अस्याद्विधायम् भीमैश्वरधरी तत्रास्यासन्वयेन निरसतसविधकृता देवायज्ञन्दन्माः अवदन्वरुणं पदम् तयज्ञं पयसि प्रोक्षन्न गुरुसञ्जानमकृतः तेन देवाय साध्यायस्ये तस्मात् यज्ञासर्वभूतः सम्प्रदम्बरराज्यं प्रचोदन्तां चक्रे वायुज्ञानं सारण्यास्ये तस्मात् यज्ञासर्वभूतः प्रदस्सायज्ञे छन्दागोवियज्ञे तस्मात् यजस्तस्मात् जायत तस्मादश्वाजायन्त एके च भयातः गावो यज्ञे तस्मात् जाता
जयपुरुषं जगतो कलिराजकल्पमुखन्यमध्यगोभावम् आवो मादरुचे ब्राह्मणोऽस्य ब्रह्मासीत् बाहुराजज्ञकृता पूर्वोदस्य द्वेषा पर्यामुषोऽजायत चन्द्रमा मनसो जाता चन्द्रो सूर्यो अजायत मुखारिन्द्रश्चाग्निश्च प्राणावायुर्जायत नाभ्यासीदन्तरिक्षं ज्येष्ठोऽजौ समवर्तत पर्यायो नित्यशतोऽग्रान् तदा लोकान् हेयामेकं पुरुषं महान् आदित्यवर्णं नवदत्तवारे सर्वाणि लोकानि व्यञ्जयेता नामानि त्वामनुशास्त्रे धाता भगवत्तादिपुराचार चक्रप्रविद्वान् प्रतिगच्छनत्रा तमेवं विद्वान् प्रयमोहि नान्यं पन्था अयनाय विद्यते यज्ञेन यज्ञवेददेवाः तानि धर्माणि प्रथमान्यानि हे अनाकं महिमानस्मृते यज्ञप्रभवे साक्षात्देवाः अध्यक्षभोगप्रतिवेदाः विश्वकर्मणः समवन्ततानि तस्य त्वष्टा विनदन्तो भवेत् तद्वरुणस्य विद्यमादामग्रे वेयामेतं वरुणं महान्तम् आदित्यवर्णं तवः परस्तात् तमेवं विद्वान् प्रयमोहि नान्यपन्था विद्यते यनाय प्रजापतिर्जगते अन्ता अजायमानो जायते तस्य लीला परिलान्तियोनिम् प्रीणां पदमिच्छन्ति वेदा यो देवेभ्यागपति यो देवानां पुरायणः भूतो यो देवेभ्यो जातः नमो हृदाय ब्राह्मणे हृदयं ब्राह्मं जनयन्त देवाग्रे तस्मैवन्नाप्रणविद्यात् तस्य देवा धर्मदेव एकले लक्ष्मी जवनोः अहोराणिमे भाग्ये नक्षत्राणि लोपम् अश्विनौ व्यासम् इष्टं मणिगान अमं मणिगान सर्वं मणिगान तच्छयो रामलीम गाढं यज्ञपदे दैवी तद्रत्नः तद्रमायुमेभ्यः ऊर्ध्वन्यकालमेभ्यः चंद्रपदे ओम शांति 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 ओम आदित्येश्वर्यतो नमो नमाभ्याय वर्धमाना यदा गोत्रभ्यो गोत्रास्य भूयिष्ठवाजो अदतेया ब्रह्म ब्रह्मा विश्वतन्नो महादेव ओम शांति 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 हरिराय आराध्याय परिणो पुराय हेमांगदाय भुजगांगदाय नमः शिवाय च नमः शिवाय विशालनीलोत्पललोचनाय विकासिपङ्के हरोचनाय समेक्षणाय विषमेक्षणाय नमः शिवाय च नमः शिवाय मन्दारमालाकलिकालकाय कपालमालाञ्चितगन्धराय दिव्यांबराय च दिगंबराय नमः शिवाय च नमः शिवाय अम्बोदरश्यामलसुन्दराय कलिप्रभातां प्रजाताय निरीश्वराय निरीश्वराय नमः शिवाय च नमः शिवाय प्रपञ्चसृष्टिमुखदासाय समस्तसंहारकाण्डवाय जगज्जनन्ये जगते पवित्रे नमः शिवाय नमः शिवाय प्रदीप्तरत्नोज्ज्वलमण्डलाय पुरन्दरमहापद्मनाभाय शिवाय नमः शिवाय नमः शिवाय एतत्परेतस्तटमिष्टं यो भक्त्या समान्यो विदेशयति प्राप्नोति सौभाग्यमनन्तकालम् भूयासमस्तसिद्धिः श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम
श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम श्रीराम जय राम जय जय राम वेदोऽयं शोकरहितः सज्जना सन्तु निर्भयाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यम् गवां मध्ये वसाम्यहम् असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतङ्गमय ॐ शान्ति शान्ति शान्ति